नमस्कार मित्राणि शुभसन्ध्या। संस्कृतभाषामनोविज्ञानं पुनश्च संस्कृतशिक्षणपद्धतीनां सम्पर्के केचन नूतनप्रश्नान् अद्य पुनश्च वयम् अत्र आलोचनां कुर्मः। अद्य पञ्चमभागे भवतां सर्वेषां स्वागतं। पूर्वमपि चतुर्षु भागेषु वयं भिन्नभिन्नप्रश्नान् अपि अत्र आलोचितवन्तः। एतत् सर्वं भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, गत्वा तत्र द्रष्टुं शक्नुवन्ति। अद्य पञ्चमभागे पुनश्च आरम्भं कुर्मः एव। यदि एतावत् भवन्तः नूतनाः सन्ति, अत्र संस्कृत मीडियम् इति इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। ततः भवन्तः संस्कृतशिक्षकनियुक्तिसम्पर्कीय प्रत्येकसूचनां भवन्तः ततः प्राप्स्यन्ते एव। पुनश्च टेलिग्राम् मध्ये अपि प्रविशन्तु। अभ्यासाय ये केऽपि प्रश्नाः सन्ति, पुनश्च विषयसम्बन्धित क्षम्यतां पाठ्यक्रमसम्बन्धितः ये केऽपि विषयाः सन्ति, तेषां PDF आदिकम् अपि भवन्तः ततः प्राप्स्यन्ते एव। तर्हि आरम्भं कुर्मः एव। चतुर्थभागे वयम् आलोचितवन्तः एकः प्रश्नः आसीत् एव। तत्रापि बहूनां संशयः अपि आसीत्। चतुर्थभागः ये दृष्टवन्तः ते एव एतस्य उत्तरं किञ्चित् कन्फ्यूस् मध्ये आसन् एव। तत्र एकं बहूनां तत्र उत्तरमासीत् व्यक्तित्वेन। एकः शिक्षकः छात्रं व्यक्तिगतरूपेण ध्यानं दद्यात्, अन्यमासीत् एव मित्रवत् इति। एतयोः मध्ये शुद्धं किम् इति बहूनां प्रश्नमपि आसीत् एव। बहूनां तत्र उत्तरमासीत् एव मित्रवत् इति, किन्तु अन्ये इतोपि बहूनाम् उत्तरमासीत् वैयक्तिकत्वेन इति। इत्युक्ते एकं छात्रं यदि वयं व्यक्तिगतरूपेण ध्यानं दद्मः चेत् तस्य, अथवा तेन यदि व्यक्तिगतरूपेण ध्यानं वयं यदि दद्मः तेन तस्य बहु लाभः भवति इति बहूनां मतम् आसीत् एव। किन्तु इतोपि बहूनां मतम् आसीत् मित्रवत् इति। तर्हि एतयोः मध्ये शुद्धं किं भवति? पश्यन्तु, एतादृश उत्तरं परीक्षासु अपि आगच्छति, प्रश्नः अपि आगच्छति। तस्मिन् स्थाने पश्यन्तु, व्यक्तिगतरूपेण यदि एकः शिक्षकः छात्रं यदि व्यक्तिगतरूपेण ध्यानं ददाति चेत् छात्रस्य तु विकासः भवति, अत्र संशयः नास्ति। किन्तु सामूहिकक्षेत्रे यदि सः छात्रं मित्रवत् आचरति, द्वितीयविकल्पः मित्रवत् आचरति, तर्हि छात्रस्य बहु लाभः भवति। अनेकेषु स्थानेषु भवन्तः व्यक्तित्वेन इति अपि नाम विकल्पमपि पश्यन्ति, किन्तु मित्रवत् यदि वयं छात्रम् आचरामः तेन बहु लाभः भवति एव। तत्र चाणक्यस्य अपि एकं वाक्यं प्रमुखं भवति, प्राप्तेषु 16 वर्षं पुत्रं शिष्यं मित्रवत् आचरेत्। यदि सः 16 वर्षीयः अस्ति, इतोपि तस्य समकालिकः यदि अस्ति, तर्हि तेन सह कीदृशव्यवहारः भवेत्? न मित्रवत्। चाणक्यस्य वाक्यम् एतद् भवति, प्राप्तेषु 16 वर्षं पुत्रं शिष्यं मित्रवत् आचरेत् इति। अतः मित्रवत् यदि वयम् एकं छात्रं पश्यामः, तर्हि सः छात्रः प्रत्येकसमस्याः समाधानं तत्र वक्तुम् अर्हति। अतः समुचितविकल्पः अत्र मित्रवत् इति भवति। परवर्ती पश्यामः, अद्यतनप्रश्नस्य प्रथमप्रश्नं पश्यामः, आलोचनां कुर्मः। सामाजिकगुणविकासाय विद्यालये आवश्यकता। छात्रस्य सामाजिकगुण इत्युक्ते समाजे यत् किमपि करणीयमस्ति तस्य गुणस्य विकासार्थं किं करणीयम् एव, विद्यालये किम् आवश्यकं? मित्रता, आत्मावलोकनं, सहयोगः, अथवा चतुर्थविकल्पः अस्ति क ख ग च। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। एतेषु कः विकल्पः समुचितः भवति? सामाजिकगुणः इत्युक्ते समाजे सः निवास्तुम् इच्छति, तदर्थं तस्य किं करणीयं? सहायता करणीयम्, अथवा मित्रता सर्वत्र करणीयं, कुत्र शत्रुता करणीया इत्यादि विषये ज्ञानं कुतः सः प्राप्स्यति, अथवा सामाजिकगुणविकासार्थं किम् आवश्यकं? तर्हि पश्यामः, अत्र समीचीनम् उत्तरं भवति मित्रता आवश्यकी अस्ति। मित्रतां विना एव समाजे स्थातुं न शक्नोति। आत्मावलोकनं, स्वयमपि अवलोकनं कुर्यात् छात्रस्य, किं सम्यक् अस्ति, किम् असम्यक् अस्ति, सः कथं कार्यं करोति, अथवा कथं समाजे स्थातव्यम् इत्यादि विषये आत्मावलोकनमपि करणीयमेव। सहयोगः, अन्यस्य यदि सहयोगः न करोति चेत् अपि समस्या अस्ति, अतः सहयोगः अपि करणीयः। अतः समुचितविकल्पः अस्ति क ख ग इति। कः विकल्पः समुचितः? क ख ग इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। द्वितीयप्रश्नः अस्ति, अनुशासनहीनतायाः कारणं नास्ति। अत्र प्रश्नः अस्ति, एकवारं पश्यन्तु। अनुशासनहीनतायाः कारणं नास्ति, एतेषु कः विकल्पः अनुशासनहीनतायाः कारणं न भवति? आर्थिकदुर्बलता, नैतिकशिक्षायाः अभावः, अध्यापकेषु नेतृत्वशक्तेः अभावः, शिक्षकाणां कार्यकुशलता। पश्यन्तु, अनुशासनहीनः यदि एकः छात्रः भवति तेन बहु क्षतिः भवति, समाजस्य बहु क्षतिः भवति। उदाहरणरूपेण एकं वदामि। एकस्मिन् नाम महाविद्यालये शिक्षकस्य कार्यकुशलता न आसीत् एव। सः सम्यक् रूपेण स्वस्य कार्यमपि न सम्पादनं कुर्वन् आसीत्। अतः तत्र किम् अभवत्? छात्राः कक्षां प्रति अपि न आगच्छन्तः आसन्।
तेन कारणेन बहुछात्राः बहवः छात्राः संस्कृतविषयमपि न नीतवन्तः, यतोहि तत्र कक्ष्यादिकं न भवति। इदानीं तत्र शिक्षकः एकः अस्ति किन्तु छात्रः कोऽपि नास्ति। अतः शिक्षकस्य कार्यकुशलता अपि तत्र अनुशासनक्षेत्रे प्रभावं पातयति। ते छात्राः इदानीं कुत्रापि उद्योगं न प्राप्तवन्तः, येन कारणेन इदानीं ते समाजे भिन्नपरिचयं प्राप्य निवसन्ति। अतः अनुशासनहीनता कानि कानि कारणानि सन्ति। एकः महत्त्वपूर्णविषयः अस्ति भाषामनोवैज्ञानिकदृष्ट्या एव। आर्थिकदुर्बलता अपि एकं कारणं भवति। नैतिकशिक्षायाः अभावः अपि एकं कारणं भवति। अध्यापकेषु नेतृत्वशक्तेः अभावः। अध्यापकः यदि नेतृत्वशक्तिं सम्यक् रूपेण सञ्चालनं न करोति तेन समस्या नास्ति। अध्यापकः यदि नेतृत्वशक्तेः अभावः अस्ति चेत् तत्र समस्या नास्ति, किन्तु शिक्षकाणां कार्यकुशलता, यदि शिक्षकाः सम्यक् रूपेण स्वकार्यस्य सम्पादनं यदि न कुर्वन्ति तेन छात्राणां बहु क्षतिः भवितुम् अर्हति। अतः अत्र अस्माकं ध्यानं भवेत्, अध्यापकेषु नेतृत्वशक्तेः अभावः यदि नास्ति चेत् तत्र समस्या नास्ति। नेतृत्वं नयति चेत् अग्रे गत्वा सः कस्यचित् दलस्य अथवा सङ्घटनस्य प्रमुखदायित्वं नेष्यति, तेन सह एतस्य सम्पर्कः नास्ति एव। अतः सम्यक् विकल्पत्र किं भवितुम् अर्हति? ऑप्शन सी एव। क्षणमेकम्, ऑप्शन सी एव अत्र सम्यक् विकल्पः भवितुम् अर्हति। परवर्ती प्रश्नः अस्ति, अध्यापकस्य सामान्यज्ञानं वर्धयति। सामान्यज्ञानम् इत्युक्ते अत्र जनरल् नालेज् इति मा चिन्तयन्तु। शिक्षकस्य जनरल् नालेज् कथं वर्धनं भविष्यति, तदर्थं यदि भवन्तः प्रयासं कुर्वन्ति चेत् तत् अलं भवति, समस्यायुक्तः भवति। छात्रः, सह अध्यापकः, स्वाध्यायः, पत्रपत्रिका। शिक्षकस्य अथवा अध्यापकस्य सम्यग्ज्ञानं कः वर्धयति? छात्रः वर्धयति अथवा सह अध्यापकः, स्वाध्यायः, पत्रपत्रिका। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव स्वाध्यायः। घ विकल्पः स्वाध्यायः एव अत्र सम्यक् विकल्पः भवति। यदि शिक्षकः स्वयम् अध्ययनं करोति चेत् तेनैव तस्य सामान्यज्ञानस्य वृद्धिः भवति। छात्रः तु न वर्धनं करिष्यति, अथवा सः अध्यापकः कदाचित् सहायतां करिष्यति, न तु वर्धयिष्यति। पुनश्च पत्रपत्रिका भवति चेत् तेनापि कः लाभः, यदि सः स्वाध्यायं न करोति। अतः समुचितविकल्पः अत्र भवति स्वाध्यायः इति। परवर्ती प्रश्नं प्रति गच्छामः। चतुर्थप्रश्नः अस्ति, छात्रेषु अयं गुणः न स्यात्। छात्रेषु अयं गुणः न स्यात्। कः गुणः? छात्रेषां समीपे परोपकारित्वं नित्यान्तम् आवश्यकि। यदि परोपकारं न करोति चेत् तेन बहु क्षतिः भवति। यथा परीक्षागृहे मध्ये यदि एकः अन्याय यदि उत्तरं न वदति, अपरस्य कृते यदि उत्तरं सः न वदति, तस्य अपि संशयस्य समाधानमपि न भवति। अतः परोपकारं तु नित्यान्तम् आवश्यकम् अस्ति एव। अतः चाणक्यः अपि परोपकारसम्पर्के उक्तवान्, परोपकाराय क्षम्यतां, पुराणं दृष्ट्वा एव एकं वाक्यं प्रसिद्धम् अस्ति, परोपकाराय स्वर्गाय कष्टं पापं परपीडनम्। अर्थात् परोपकाराय, यदि तत्रापि वाक्यं प्रसिद्धम् आसीत् एव, व्यासस्य वाक्यम् आसीत्, यदि कश्चन परोपकारं करोति चेत् तेन स्वर्गप्राप्तिः भवति, तस्य स्वर्गप्राप्तिः भवति। अतः परोपकारित्वं तु नित्यन्तम् आवश्यकं। द्वितीयमस्ति स्वार्थवृद्धिः। एतत्तु न आवश्यकी अस्ति एव। स्वस्य स्वार्थसाधनार्थं छात्रस्य गुणः न भवेत् एव। स्वार्थी छात्रः न कदाचित् समाजे आवश्यकी। समूहसञ्चालनम्, एकस्य गणस्य सञ्चालनमपि तस्य दायित्वं भवेत्, तादृशगुणः स्यात् एव। न कोऽपि अयं विकल्पः न भवति। अतः पश्यामः चेत् अत्र समुचित उत्तरं भवति, छात्रस्य कं गुणः भवेत्, न स्वार्थवृद्धिः एतद् न भवेत्, अयं गुणः कदापि न भवेत् एव। अतः समुचितविकल्पः अत्र स्वार्थबुद्धिः इति भवति। परवर्ती प्रश्नः अस्ति, मनोविज्ञानम् अनुगुणं शिक्षा भवति। विषयकेन्द्रिता, बालकेन्द्रिता, शिक्षककेन्द्रिता, प्रशासनकेन्द्रिता। मनोविज्ञानिक अनुसारं शिक्षा कस्य केन्द्रिता भवति? विषयकेन्द्रिता, बालकेन्द्रिता, शिक्षककेन्द्रिता, प्रशासन अधीनकेन्द्रिता। इदानीं समये समये एव एतस्य परिवर्तनं भवति एव। यथा पश्यन्तु, पूर्वं शिक्षा अस्माकं किम् आसीत्? विषयकेन्द्रितम् आसीत्, पुनश्च शिक्षककेन्द्रितम् अभवत्। किन्तु इदानीं किम् अस्ति? अस्माकं शिक्षा बालकेन्द्रितम्, इत्युक्ते चैल्ड् सेण्टर्। प्रारम्भिकसमये किम् आसीत् इत्युक्ते विषयकेन्द्रिकम् आसीत्। परवर्ती प्रश्नं प्रति गच्छामः। क्षणमेकं। प्रश्नः अस्ति, भारतीयशिक्षादर्शनेषु प्रभावः अस्ति। भारतीयशिक्षादर्शने कस्य प्रभावः अस्ति? पाश्चात्यानाम्, आश्रमव्यवस्थायाः, पुरुषार्थचतुष्टयस्य, अथवा आधुनिकतायाः। समुचित उत्तरं किं भवितुमर्हति भवन्तः अत्र वक्तुं शक्नुवन्ति। अत्र स्क्रीन् मध्ये सम्यक् रूपेण लेखनं न भवति।
भारतीयशिक्षादर्शनेषु प्रभावः कस्य अधिकः अस्ति? पाश्चात्यानाम् इत्युक्ते वैदेशिकानाम्। आश्रमव्यवस्था यत् गुरुकुलव्यवस्था तस्य प्रभावः अस्ति वा अथवा पुरुषार्थचतुष्टयस्य अस्ति वा अथवा आधुनिकतायाः तु प्रभावः नाम इदानीम् आधुनिकशिक्षामध्ये यत्किमपि भवति तत्सर्वमेव पाश्चात्यतः आगच्छति, अतः आधुनिकः भवितुं न अर्हति, वैदेशिकानाम् अपि भवितुं न अर्हति, प्रथमचतुर्थविकल्पः तु कदापि भवितुं न अर्हति। अतः न द्वितीय अथवा तृतीय एतयोः मध्ये एतयोः एव एकः भवितुम् अर्हति। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति आश्रमव्यवस्था। भारतीयगुरुकुलशिक्षाव्यवस्था मध्ये अथवा भारतीयशिक्षादर्शनमध्ये कस्य अधिकं महत्त्वम् आसीत् इत्युक्ते तत्र आश्रमव्यवस्थायाः एव अधिकं महत्त्वम् आसीत् एव। परवर्ती प्रश्नं प्रति गच्छामः। ततः पूर्वं पुरुषार्थचतुष्टय इति शब्दस्य अर्थम् एकवारम् अवगच्छन्तु। धर्म अर्थ काम मोक्ष एतत् चतुष्टयमेव भवत्येव पुरुषार्थचतुष्टय। तदर्थमेव नाम संसारे मानवः एव किं करोति, वेदानाम् अध्ययनं करोति। पुरुषार्थचतुष्टये एव प्राप्तिः एव सर्वदा मनुष्याणामपि लक्ष्यं भवति एव। अतः कदाचित् प्रश्नः अपि पुरुषार्थचतुष्टये भवितुम् अर्हति, के एतेषु कः पुरुषार्थचतुष्टयेषु न आगच्छति इति कदाचित् प्रश्नः भवितुम् अर्हति एव। तत्र धर्म अर्थ काम मोक्ष एतत् चतुष्टयमेव भवति पुरुषार्थचतुष्टयः। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमः प्रश्नः, उपनयन संस्कारेण बालः कथ्यते। केषुचित् स्थानेषु एतद् बटुः इति शब्दस्य प्रयोगः अत्र भवति। उपनयन संस्कारेण बालः किं कथ्यते? गृहस्थ, ब्रह्मचारी, गुरुः इति अथवा द्विजः। एतदर्थं ब्राह्मणानां सम्पर्के एकं प्रसिद्धम् एकं श्लोकम् अस्ति। जन्मना जायते शूद्र, उपनयनात् भवेत् द्विजः, वेद अध्ययनेन भवेत् विप्र, ब्रह्मं जानति इति ब्राह्मणः। ब्राह्मणानां सम्पर्के एकं वाक्यं किमस्ति? जन्मना सर्वे जनाः शूद्र इति नाम्ना एव प्रसिद्धः भवन्ति, शूद्ररूपेण एव जन्मग्रहणं कुर्वन्ति। यद्यपि तस्य वंशकुल भिन्नं भवति तथापि ते शूद्ररूपेण एव जन्म तेषां भवति। यथा कर्णस्य जन्मं पश्यन्तु, यद्यपि वंशकुलः श्रेष्ठः आसीत् तथापि सः शूद्रस्य गृहे एव तस्य निवासादिकं भवति। अतः आजीवनं तं जनाः शूद्र इति चिन्तितवन्तः, नीचकुलस्य इति चिन्तितवन्तः। अतः यावत्पर्यन्तम् एकस्य बालस्य जन्म कुत्रापि भवतु, यदि तस्य उपनयनसंस्कारः एकवारं भवति चेत् सः द्विजः इति उच्यते। अनन्तरं किम् उच्यते? द्विजः। उपनयनसंस्कारेण बालः किं कथ्यते? द्विजः इति उच्यते। इत्युक्ते द्वितीयं जन्मं सः प्राप्नोति। द्विज इति शब्दस्य अर्थं भवति द्वितीयं जन्मं प्राप्नोति। परवर्ती समये किम् अस्ति? अनन्तरं सः वेद अध्ययनं करोति, शिक्षाग्रहणं करोति। तस्मिन् समये सः विप्रः इति उच्यते। विप्र इत्युक्ते श्रेष्ठब्राह्मणः। तदनन्तरं यदि सः ब्रह्मं ज्ञानं प्राप्नोति, तर्हि सः ब्राह्मणः इति कथ्यते एव। अस्तु, अत्र सम्यक् विकल्पः भवति द्विजः इति। उपनयनसंस्कारेण द्विजः इति उच्यते। कः उपनयनसंस्कारः करोति इत्युक्ते गुरुः करोति। परवर्ती प्रश्नः अस्ति, समाजे शिक्षकस्य स्थानम् उन्नतम् अस्ति। केन कारणेन समाजे शिक्षकस्य स्थानम् उन्नतम् अस्ति? धनकारणात्, ज्ञानकारणात्, सामाजिकत्वात्, नागरिकनिर्मातृत्वात्। कस्य कारणात् संसारे समाजे शिक्षकस्य स्थानम् उन्नतम् अस्ति? पश्यन्तु, अत्र समीचीनविकल्पं भवति नागरिकनिर्माणकारणात्। एक उत्तमनागरिकाणां निर्माणं करोति शिक्षकः, अतः तस्य स्थानं समाजे सर्वोपरि अस्ति। यथा पश्यन्तु, धनबलेन कोऽपि उन्नतस्थानं प्राप्तुं न अर्हति। धनकारणेन ये सर्वे खलु धनिकाः सन्ति ते एव उन्नतस्थानं प्राप्स्यन्ति, किन्तु तथापि धनिकाः अपि शिक्षकेभ्यः प्रणामं कुर्वन्ति, नमस्कुर्वन्ति। तस्य कारणं भवति धनबलेन उन्नतस्थानं प्राप्तुं न वयं शक्नुमः। ज्ञानेन यदि सर्वे उन्नतस्थानं प्राप्नुवन्ति तर्हि किं भवति? न बिन् लाडेन् आसीत् एव, एकः वैज्ञानिकः आसीत्, ज्ञानबलेन कुप्रभावः समाजे स्थापयति, अतः अयमपि न भवति। परवर्ती समये सामाजिकत्वात्, समाजे सम्यक् रूपेण व्यवहारं करोति, सर्वेषां सहायतां करोति। न किमर्थमस्ति? नागरिकनिर्माणं। शिक्षकः समाजे उत्तमनागरिकाणां निर्माणं करोति, समाजे उत्तमनागरिकाणां निर्माणं करोति, अतः तस्य स्थानं सर्वोपरि भवति एव। परवर्ती समये अस्ति अनुशासनस्य अर्थः भवति। अनुशासन इति शब्दस्य कः अर्थः अस्ति?
यत्र शासनस्य आवश्यकता नास्ति तदेव अनुशासनमिति उच्यते एव। यत्र शासनं न भवति तदेव अनुशासनं, यत्र शासनस्य आवश्यकता नास्ति तत्र प्रताडनं न भवति, दण्डः तत्र न भवति, नियन्त्रणाय अपि न कोऽपि सूचयति, तत्र छात्राः यथा विहङ्गाः यथा गच्छन्ति आकाशमार्गे तथा पङ्क्तिमध्ये गच्छन्ति, तदर्थं तस्य कृते न कोऽपि आदेशं ददाति। पिपीलिकाः यदा गच्छन्ति एका पङ्क्तिमध्ये एव तेषां गमनागमनं भवति, तदर्थमपि तेषां तस्य कृते न कोऽपि नियमः अस्ति। तस्य प्रमुखः पिपीलिका अपि न वदति एवं पङ्क्तिमध्ये वयं गच्छामः इति, किन्तु तत्सर्वं किम् अस्ति? अनुशासनम्। अनुशासन इति शब्दस्य किम् अर्थम् अत्र आगच्छति? न बाह्य आन्तरिक विकास, बाह्यज्ञानं पुनश्च आन्तरिक, एतयोः विकासः एव उच्यते एव अनुशासनम् इति। अनुशासनेन विना समाजे न कोऽपि स्थातुमपि शक्नोति एव। परवर्ती प्रश्नः अस्ति, गृहकार्यं कीदृशं भवेत्? वयं तु गृहकार्यं छात्रेभ्यः दद्मः एव, यद्यपि नियमः अस्ति गृहकार्यं न भवतु इति, तथापि वयं गृहकार्यं लघुरूपेण दद्मः एव। गृहकार्यं कीदृशं भवेत्? लिखितं, मौखिकम्, उभयविधं न भवेत्। मतानुगुणं तु सर्वे छात्र बाल्यकाले छात्रसमये सर्वे चिन्तयन्ति गृहकार्यं मा भवतु इति, किन्तु गृहकार्यद्वारा छात्रस्य पठने एव तस्य रुचिः आगच्छति। गृहकार्यद्वारा पठने सः अपि लिप्तः भवति। यदि गृहकार्यं न भवति चेत् सः न पठति, पठने ध्यानमपि न प्रयच्छति। अतः गृहकार्यं लिखितं भवेत्, हस्ताक्षर पुनश्च तस्य अभिव्यक्त्यात्मककौशलस्य विकासार्थं लिखितं भवेत्। कदाचित् लेखनद्वारा बहु कष्टं भवति, अतः लघुबालानां कृते, प्राथमिकछात्राणां कृते मौखिकं भवेत्। अतः समुचितविकल्पः उभयविधम् इति। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षा अनिवार्या भवति। शिक्षा अनिवार्या किमर्थमस्ति? सर्वाङ्गीनविकासाय, राष्ट्रप्रगति, संस्कृत्य उत्थानाय एतेभ्यः सर्वेभ्यः शिक्षा किमर्थम् अत्यन्तम् आवश्यकं भवति इति एकवारं पश्यामः चेत् तत्र समीचीनं विकल्पं भवति। जनस्य सर्वाङ्गीनविकासे शिक्षा आवश्यकी, अत्र संशयः न भवेत् एव। राष्ट्रस्य प्रगतिनिमित्तमपि शिक्षा आवश्यकी, अत्रापि संशयः न भवेत्। संस्कृत्याः उत्थानाय, अस्माकं भारतीयसंस्कृतिः भवतु अथवा अन्यप्रदेशस्य संस्कृत्याः उत्थाननिमित्तम् अपि शिक्षा आवश्यकी अस्ति। अतः अयं विकल्पः अपि समीचीनम् अस्ति। अतः अत्र समुचितविकल्पः किम् अस्ति? एतेभ्यः सर्वेभ्यः इति। समुचितविकल्पः अत्र एतेभ्यः सर्वेभ्यः, सर्वाङ्गीनविकासाय, राष्ट्रप्रगतिनिमित्तं, संस्कृत्याः उत्थानाय अपि शिक्षा आवश्यकी। अतः समुचितविकल्पः चतुर्थः एव। परवर्ती अस्ति, का आपस्तु बुद्धिदात्री। अत्र आपस्तु इति शब्दस्य अर्थं भवति विपत्काले, समस्यासमये का बुद्धिदात्री भवति। तदर्थं चाणक्यस्य अपि एकं प्रसिद्धं वाक्यं भवति। इदानीं चाणक्यनीति पुनश्च हितोपदेश आफ्लैन् कक्षा भवति, योजना अस्ति ऑनलाइन तस्यापि कक्षा आगमिष्यति इति। योजना चलति, अग्रे आगमिष्यति निश्चयेनैव। तत्र चाणक्यः विद्याविषये ज्ञानेषु बहु किमपि उक्तवान् एव। विद्या प्रवासेषु मित्रं भवति। विदेशे यदि भवन्ति तत्र भवतः मित्रः का भवति? न विद्या एव। का आपस्तु बुद्धिदात्री, असुविधा समये अथवा आपस्तु इत्युक्ते समस्या समये का बुद्धिदात्री भवति। पश्यामः चेत् तत्र समुचितविकल्पः भवति समुचितशिक्षा इति। समुचितशिक्षा एव असुविधा समये बुद्धिदात्री भवति। परवर्ती प्रश्नं पश्यन्तु। शिक्षायाः सर्वोत्कृष्टम् उद्देश्यं किं? धनोपार्जनम्, उपाधिलाभः, सुनागरिकनिर्माणं, व्यवसायनिष्ठावर्धनं। पश्यामः चेत् अत्र समुचितविकल्पः भवति सुनागरिकानां निर्माणं। वयं शिक्षां दद्मः, किन्तु तेन यदि एकस्य छात्रस्य उत्तमनागरिकस्य यदि निर्माणं न भवति तेन न कोऽपि लाभः। पाठं न पठित्वा अपि जनाः धनोपार्जनं कर्तुं शक्नुवन्ति एव। इदानीं तु धनं दत्त्वा अपि उपाधयः अपि प्राप्तं भवति। अतः उपाधिप्राप्ति, धनोपार्जनम् एतत् सर्वं शिक्षायाः लक्ष्यं न भवेत् एव। व्यवसायविषये अस्ति, जनाः पाठं न पठित्वा अपि उत्तमव्यवसायरूपेण अपि समाजे प्रतिष्ठां प्राप्नुवन्ति। अतः अत्र समीचीनं विकल्पं किं भवति? सुनागरिकनिर्माणम्। एकस्य उत्तमनागरिकस्य निर्माणमेव अस्माकं सर्वदा लक्ष्यं तत्र भवेत् एव। अतः समुचितविकल्पः अत्र सुनागरिकनिर्माणम् इति भवति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तके सर्वाधिकमुख्यप्रकाराः सन्ति। पाठ्यपुस्तके कीदृशाः उपकरणानि सन्ति? पाठ्यपुस्तके इति वदति। श्रव्यं, दृश्यं, दृश्यश्रव्यम्, उपयुक्तं सर्वं। बहवः अत्र उपयुक्तं सर्वम् इति अपि चयनं कुर्वन्ति, किन्तु अत्र उपयुक्तं सर्वं न भवति। पश्यन्तु, पाठ्यपुस्तके कीदृशानि उपकरणानि भवन्ति, कीदृशप्रकाराः सन्ति? केवलं पाठ्यपुस्तकं दृश्य उपकरणम् एकमस्ति। पाठ्यपुस्तकात् वयं किमपि शब्दं श्रोतुं न पारयामः। अतः समुचितविकल्पः अत्र किं भवति? दृश्यम् इति।
परवर्ती प्रश्नः अस्ति उपकरणानां सम्पर्के एकं स्वतन्त्रं सत्रम् अस्ति, तत् सत्रं भवन्तः द्रष्टुं शक्नुवन्ति। उपरि ऐ बटन् मध्ये तस्य लिङ्क् अहं स्थापयामि। निम्नलिखितेषु दृश्यम् उपकरणम् अस्ति। एतेषु दृश्यम् उपकरणं किम् अस्ति? ग्रामोफोन्, चलचित्रं, टेप् रेकार्डर्, फ्लेक्स् कार्ड्। दृश्यम् उपकरणम् इति पृच्छति। पश्यन्तु, ग्रामोफोन् द्वारा वयं श्रोतुं शक्नुमः, न द्रष्टुं। चलचित्रं दृश्यश्रव्य अस्ति, अतः एतदपि न भवितुम् अर्हति। टेप् रेकार्डर् केवलं श्रवणमस्ति। फ्लेक्स् कार्ड् इत्युक्ते यद् चार्ट् कार्ड् इत्यादिकं भवति तदेव अस्ति। अतः समीचीनविकल्पम् भवति डी आप्शन् एव, आप्शन् चतुर्थ एव अत्र सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षणे दृश्यसाधनानां सम्बन्धः भवति। शिक्षणेन सह, विद्यालयेन सह, ज्ञानेन्द्रियेण सह कोऽपि न। अस्माकं शिक्षाक्षेत्रे दृश्यसाधनानां सम्पर्कः केन सह भवति? कोऽपि न इति न भवति, पुनश्च विद्यालयेन अपि न भवति। समीचीनविकल्पम् इति पश्यन्ति चेत् अत्र किं भवति? शिक्षणेन सह। दृश्यसाधनानां सम्पर्कः शिक्षणेन सह, अस्माकं शिक्षाव्यवस्थायाः सह एव सम्बन्धितः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रारम्भिकस्तरस्य छात्रः मुख्यरूपेण किं पठनम् इच्छति? लघुबालाः, प्रारम्भिक इत्युक्ते प्रथमकक्षातः चतुर्थी पञ्चमी कक्षापर्यन्तं छात्राः किं पठितुम् इच्छन्ति? ततः पूर्वं विकल्पान् पश्यन्तु। ततः पूर्वम् एकः प्रश्नः अस्ति, लघुबालाः किं द्रष्टुम् इच्छन्ति? उत्तरम् आगच्छति, लघुबालाः कार्टून् इत्यादिकं द्रष्टुम् इच्छन्ति। अतः प्रारम्भिकस्तरस्य छात्राः मुख्यरूपेण किं पठनम् इच्छन्ति? नाटकं न, उपन्यासमपि न, समाचारपत्रमपि न, तर्हि किं पठितुं वा श्रोतुम् इच्छन्ति? कथामेव। कथादिकम् एव तेषां पुस्तके सर्वदा भवति एव, न तु अन्यविषयाः भवन्ति। अतः समुचितविकल्पः अत्र भवति कथाम् इति। परवर्ती प्रश्नं पश्यन्तु। संस्कृतभाषायां मूल्याङ्कनं महत्त्वम् अस्ति। छात्राणां प्रगतेः ज्ञानं प्राप्तुम्, उद्देश्यानां प्राप्ति सहायकनिमित्तं, व्यक्तिगतमार्गदर्शने सहायकविषये तदर्थम् आवश्यकी अस्ति मूल्याङ्कनम्, अथवा सर्वे विकल्पाः समीचीनाः सन्ति। पश्यन्तु, किमर्थमेव संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वम् अस्ति। छात्रस्य प्रगतिविषये ज्ञातुं मूल्याङ्कनम् आवश्यकम्। वयं किमर्थं पाठयामः, छात्रस्य उद्देश्यं किम् अस्ति तद् ज्ञातुमपि मूल्याङ्कनं सहायतां करोति। अतः अयं विकल्पः अपि शुद्धं भवति, द्वितीयविकल्पः। व्यक्तिगतमार्गदर्शने अपि सहायकं करोति। छात्रः कथं पठेत्, तस्य अग्रे किं करणीयम् इत्यादि विषये ज्ञातुम् अपि मूल्याङ्कनस्य महत्त्वं भवति। अतः समुचितविकल्पः किं भवति? उपयुक्त सर्वे इति। परवर्ती प्रश्नः अस्ति। वर्तमानसमये संस्कृतपरीक्षा आयोजिता भवन्ति। इदानीन्तनसमाजे संस्कृतपरीक्षायाः परीक्षायां कीदृशाः प्रश्नाः भवन्ति इति प्रश्नः अस्ति। सामान्यरूपेण वस्तुनिष्ठरूपे केवलम् ऑब्जेक्टिव् आगच्छति, नाट् टु सब्जेक्टिव्, अथवा मौखिकरूपेण केवलं ओरल् टेस्ट् भवति, न तु रिटर्न् टेस्ट् अस्ति, अथवा निबन्धरूपे केवलमेव लाङ्ग् टैप् आफ् प्रश्नाः आगच्छन्ति, न तु लघु उत्तरात्मकप्रश्नाः आगच्छन्ति। समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। इदानीन्तनसमाजे अथवा इदानीं संस्कृतपरीक्षा कीदृशा आयोजिता भवति? उपयुक्त सर्वे, वस्तुनिष्ठप्रश्नाः भवन्ति, अत्र संशयः नास्ति। केषुचित् स्थानेषु मौखिकरूपेण परीक्षा भवति, ओरल् टेस्ट् भवति, तदपि सत्यमस्ति। निबन्धात्मकप्रश्नाः आगच्छन्ति, केवलं लाङ्ग् टैप् आफ् प्रश्नाः अपि भवन्ति, तदपि समीचीनम् अस्ति, तत्रापि संशयः न भवेत्। अतः पश्यामः चेत् समीचीनम् उत्तरं सर्वे इति विकल्पः सम्यक् अस्ति। परवर्ती प्रश्नः अस्ति। संस्कृतशिक्षणस्य प्रमुखम् उद्देश्यम् अस्ति। संस्कृतशिक्षणस्य किम् उद्देश्यम् अस्ति इति प्रश्नं करोति। रक्षात्मक, ज्ञानात्मक, सृजनात्मक, उपयुक्तं सर्वे। संस्कृतशिक्षणस्य पश्यामः चेत् उद्देश्यम् अस्माकं रक्षात्मकः अस्ति, ज्ञानात्मकं सर्वत्र भवति, सृजना इत्युक्ते प्रकाशनात्मक, यत् चिन्तयामः, यत् किमपि रचनां कुर्मः तदेव अस्ति सृजनात्मक इति। इत्युक्ते किमपि रचनां कुर्मः, किमपि लिखामः, गीतं लिखामः, कवितां लिखामः, गद्यं लिखामः, कथा लिखामः, अस्माकं निकटे एव सन्निहितः एव कलायाः विकासः एव सृजनात्मकः इति उच्यते। अतः समीचीनविकल्पः अत्र किं भवति? उपयुक्त सर्वे इति। चतुर्थविकल्पः सम्यक् अस्ति। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं पुनश्च केचन महत्त्वपूर्णप्रश्नान् अपि आलोचितवन्तः। पुनश्च अग्रे अपि तद्वदेव पुनश्च श्वः केचन इतोपि महत्त्वपूर्णप्रश्नान् आलोचयामः। तावत्पर्यन्तं मित्राणि विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि।